नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हरिः ओम्। श्री गुरुभ्यो नमः। हरिः ओम्। नमः सर्वेभ्यः। प्रथमपाठे एकविषयं अहं त्यक्तवती। श्लोकः परीक्षायां मध्ये एकपदेन उत्तरं ददातु अथवा एक श्लोकः लिखतु मेलयतु इति भविष्यामः। श्लोकं कण्ठस्थीकरणम् अदावदु मनपाडं पण्றது उत्तमम् अस्ति। एकैक श्लोकं बहु मुख्यं। धेनुः श्लोकम् अस्ति, तुलसी माहात्म्य श्लोकं, सुरभि श्लोकम् इति अनेके श्लोकाः भवन्ति। सर्वे निश्चयेन श्लोकं पठितुं प्रयत्नं कुर्वन्तु। का पुनः वदति? एकनिमिषम्। गीता भगिनी भवती वदति वा? भवती अनुवदतु। प्रयत्नं करोमि। उत्तमम्। अहं वदामि, भवती अनुवदतु। यत्त्वगस्थिगतं पापम् अनुवदतु। रिपीट्। यत्त्वगस्थिगतं पापम् यत्त्वगस्थिगतं पापम् गतं पापं देहे तिष्ठति मामके। प्राशनं पञ्चगव्यस्य प्राशनं पञ्चग वाइस ब्रेक आदि जी எனக்கு प्राशनं पञ्चगव्यस्य गव्यस्य श्रूयते भगिनि। पञ्चगव्यस्य दहत्यग्नि रिवेन्दनम्। उत्तमं भगिनि, धन्यवादः। पुनः का वदति? सन्ध्या देवी भगिनी, भवती प्रयत्नं करोतु। अहं भगिनि। यत्त्वगस्थिगतं पापम् देहे तिष्ठति मामके। मामके प्राशनं पञ्चगव्यस्य दाहत्यग्निरिवेधनम्। पुनः दहति अग्निः इवेधनम्। दहत्यग्निरिवेधनम्। दहति अग्निः रिवेधनम्। पवर् पायिण्ट् दृश्यते वा? हलो। दृश्यते वा? पवर् पायिण्ट् मध्ये अस्ति, श्लोकम् अस्ति। पवर् पायिण्ट् न दृश्यते वा? न दृश्यते। दृश्यते
भगिनी सर्वे म्यूट् करोतु एकनिमिषम् समये वदतु एकनिमिषम् मिस्टर और मिसेस चार्ली का बचना मुश्किल है। दृश्यते वा एकमेव वदतु। दृश्यते भगिनी। धन्यवादः। यस्त्वगस्थिगतं पापं देहे तिष्ठति मामके प्राशनं पञ्चगव्यस्य दहत्यग्निरिवेन्दनम्। पञ्चगव्यस्य माहात्म्यम् अस्मिन् श्लोके भवति। सर्वे म्यूट् करोतु। उमा भगिनी उमा भगिनी कृपया म्यूट करोतु। पञ्चगव्यस्य माहात्म्यमस्ति। अस्माकं शरीरे बहवः पापानि सन्ति। शरीरस्य अन्ते अस्तिः इत्युक्ते बोन्, त्वग् इत्युक्ते स्किन्। शरीरे त्वग् अस्ति, गतं पापं गतम् अस्ति। पञ्चगव्यस्य माहात्म्यं किम्? यथा अग्निः दहति, सर्वे दहति, तादृशं यदि वयं पञ्चगव्यं पिबामः चेत्, प्रयोगं करोति चेत् देहे तिष्ठति सर्वाणि पापानि पञ्चगव्यं दहति इति अर्थमस्ति। लघु लघु अर्थमेव वर्गे वयं वदामः। यदि प्रयत्नं करोति चेत् सर्वे खण्डति कुर्वन्तु, मनपाडं पण्णु। 10 श्लोकं, 10 श्लोकाः सन्ति, 10 श्लोकाः निश्चयेन कण्ठस्थी करोतु। अग्रे वयं गच्छामः। शत्रुप्रत्ययः इति एकः विषयः अस्ति। व्याकरणसम्बन्धः अस्ति, किन्तु जस्ट् इंट्रोडक्शन् एव भवति परीक्षामध्ये। पुस्तके अनेके प्रत्ययाः दत्तमस्ति। लट् लकार, तुमुन् प्रत्यय, पट् धातु, गम् धातु। तस्मिन् मध्ये एक नूतन प्रत्ययः, यदा तुमुन् प्रत्ययः, इक्त्वा प्रत्ययः, तवतु प्रत्ययः इति भवति। शत्रुप्रत्ययः इति नूतन प्रत्ययः। लघु जस्ट् इंट्रोडक्शन् मट्टुन परीक्षा मध्ये भवति। लघु रूपमेव अहं वदामि, जस्ट् स्माल् इंट्रोडक्शन्। शत्रुप्रत्ययः इत्युक्ते किं? यदि एकः कार्यद्वयं करोति, एककार्यं करोति समानसमये द्वितीयकार्यम् अपि करोति। रम्या भगिनी एक उदाहरणं वदतु। सर्वे इदानीं वयं मल्टिटास्किङ्ग् कुर्वन्तु। यदि वयं पाकं करोतुं समये वयं संस्कृतपाठं शृणोमि इति एक उदाहरणं वदतु भगिनि। यदा भोजनं खादति, खादनसमये किं करोति? बालकाः दूरदर्शनं पश्यन्ति। अत्र कार्यद्वयम् अस्ति। कार्यद्वयं किम्? एकक्रियापदं खादति इति क्रियापदमस्ति। द्वितीयक्रियापदं किं? द्वितीयक्रियापदं पश्यति इति क्रियापदं द्वि भवति। प्रथमक्रियापदं खादति, द्वितीयक्रियापदं पश्यति। किं पश्यति? दूरदर्शनं पश्यति। अत्र पश्यतु, एकः बालकः अस्ति। एकः बालकः हस्ते पुस्तकं स्वीकरोति, किन्तु पठति, समानसमये
दूरदर्शनं पश्यति बालकः पठन् दूरदर्शनं पश्यति अत्र लिङ्गभेदमस्ति बालकः इति भवति चेत् बालकः किं लिङ्गमस्ति पुल्लिङ्गः अस्ति तादृशं बालकः पठन् किमर्थं भवति लट्लकारप्रयोगं पठति पठतः पठन्ति इति अस्ति बहुवचनम् अत्र ति इति अक्षरं त्यजतु पठन्ति इति अक्षरं भवति ति एण्डल ति वर्दलिया अद तिय विट्टुटाना पठन् इति भवति तद् एव शत्रुप्रत्यय पुल्लिङ्गः इति भवति एकः शिशुः अस्ति शिशुः किं करोति क्षीरं पिबति क्षीरं पिबन् समये शिशोः माता कथां वदति शिशुः किं करोति पिबन् समये कथामपि शृणोति शिशुः क्षीरं पिबन् कथां शृणोति पिबति पिबतः पिबन्ति ति त्यजतु त्यजतु मीन्स् गुट्टुडुगो रिमूव् इट् पिबन् इति भवति तादृशं पुल्लिङ्गः शत्रुप्रत्ययः पुल्लिङ्ग शब्दमस्ति स्त्रीलिङ्गपदं कदा भवति कथं भवति स्त्रीलिङ्गपदं महिला भगवान् नमति नमन समये किं करोति श्लोकं वदति प्रार्थना करोति प्रार्थना कर्तुं समये सा श्लोकमपि वदति महिला नमन्ति अत्र पश्यतु नमति नमतः नमन्ति इति रट्लकारप्रयोगं प्रथमपुरुषे भवति अत्र नमन्ति इति ह्रस्वं कुरिल् भवति नमन्ति इति भवति चेत् तत् शत्रुप्रत्ययः इति अस्ति महिला नमन्ति श्लोकं वदति कार्यद्वयं करोति प्रार्थना करोति श्लोकमपि वदति कार्यद्वयं करोति चेत् तदेव शत्रुप्रत्ययः आङ्ग्लभाषायां मध्ये while इति शब्दमस्ति while studying the boy is watching TV while running she listens to music while कार्यद्वयं समानमस्ति कार्यं सेल्स् पण्डता while इति प्रयोगमस्ति आङ्ग्लभाषामध्ये while reading while studying केटुकोण्डे पठितुकोण्डे इति भवति चेत् तत् अस्ति शत्रुप्रत्ययः बालिका किं करोति बालिका मार्गे गच्छति गच्छन् समये किं करोति सा गीतं शृणोति बालिका गच्छन्ती गीतं शृणोति बालिका गच्छन्ती गीतं शृणोति शत्रुप्रत्यय नपुंसकपदम् अपि भवति गच्छत् इति पुस्तकमध्ये पुल्लिङ्ग-स्त्रीलिङ्ग उदाहरणमेव दत्तमस्ति पट् इति धातोः एकवाक्यं वदतु श्रीप्रिया वदतु पठन् इति प्रयोगं कृत्वा वदतु हरि ओम् बालकः पठन् पाठं लिखति पाठं पठति समानमेव लिखति उत्तमम् उत्तरादि भवती प्रयत्नं करोतु पठ् दातु पठन्ति स्त्रीलिङ्गपदम् बालिका पठन्ति मोबाइल जङ्गमदूरवाणी पश्यति जङ्गमदूरवाणी पश्यति പഠിക്കണം she is doing two things कथं वदति बालिका पठन्ति खादति खादति अल्पाहारं खादति उत्तमम् अल्पाहारं खादति उत्तमं वैद्य शर्माजी भवान् प्रयत्नं करोतु गच्छन्
गच्छन् पुल्लिङ्गं पुल्लिङ्गं एकवचनं वा एकवचनम् अस्ति बालकः गच्छन् गीतं शृणोति गीतं शृणोति मार्गे गच्छन् गीतं शृणोति उत्तमं शुभश्री जी भवती प्रयत्नं करोतु गच्छति महिला गच्छति गच्छन्ति गच्छन्ति पाठं पठति पाठं पठति मार्गे गच्छति गच्छन् समये यानेन गच्छति यानेन गच्छन्ति पाठं पठति उत्तमं शान्ति भगिनी नमन् वदतु गच्छन्ति नम् दातुं वदतु पुस्तकमध्ये पुल्लिङ्गस्त्रीलिङ्गपदमेव दत्तमस्ति नमन् भक्तः देवं देवः नमन् देवं देवं द्वितीयपदमस्ति नमन् श्लोकं शृणोति श्लोकं शृणोति नमन् समये श्लोकं शृणोति उत्तमं सङ्गीता भगिनी नमन्ति वदतु धन्यवादः बालिका नमन्ति श्लोकं वदति नमन्ति श्लोकं वदति उत्तमं वदति उत्तमं बहु उत्तमं सन्ध्या रविजी भवती वदतु पिबन् ओके न श्रूयते भगिनी नौ can you listen? इदानीं श्रूयते वदतु वदतु I can take any lingam. पिबन् इत्युक्ते सुकृतमेव भवति Okay. बालकः क्षीरं पिबन् भोजनं भोजनं करोति चिन्ता मास्तु वयं गङ्गाजलं पिबन् समये किं कुर्वन्ति स्नानं वयं गङ्गाजलं पिबन् समये यदि गङ्गा कोऽपि काशीनगरे गङ्गाजलं पिबन् समये राम राम इति तवं राम राम वदति जलं पिबन् समये देवस्य नाम वदति उत्तमं पिबन्ति महिला भवती नास्ति धन्यवादः सन्ध्या अन्य एकसंज्ञा अस्ति सन्ध्या रवि समाप्तम् अन्य एकसंज्ञा अपि अस्ति सन्ध्या भगिनी सर्वे म्यूट् करोतु सन्ध्या भगिनी अस्ति वा सन्ध्या लास्ट् नेम् किम् अस्ति रघु वा सन्ध्या रघु अप्रिया महेश जी भवती प्रयत्नं करोतु पिबन्ति प्रिया जलं पिबन्ति आपणं गच्छति आपल गच्छन् समये जलं पिबन्ति while going to shop she is drinking water उत्तमम् तदस्ति शत्रुप्रत्ययः यदि कार्यद्वयं समानसमये करोति चेत् तत् अस्ति शत्रुप्रत्ययः तादृशमेव एक द्वि बहुवचनं भवति सप्तविभक्तयः अपि भवति उदाहरणम् एव अहं वदामि पठन् पठन्तौ पठन्तः इति पुल्लिङ्गपदमस्ति प्रथमा विभक्ति स्त्रीलिङ्गपदं नदी शब्दस्य समानमस्ति पुल्लिङ्गपदं
किं शब्दस्य समानमस्ति? भवान् शब्दस्य समानमस्ति। भवान् भवन्तौ भवन्तः इति पठन् पठन्तौ पठन्तः। स्त्रीलिङ्गपदं किमस्ति? नदी शब्दस्य समानमस्ति। पठन्ति पठन्त्यौ पठन्त्यः। नपुंसकलिङ्गं पठत् पठन्ति पठन्ति इति भवति। पुस्तकमध्ये एकवचनं पुल्लिङ्ग स्त्रीलिङ्ग उदाहरणम् एव दत्तमस्ति। अत्र पश्यतु, एकपाठे अनेके धातवः दत्तमस्ति। सर्वे वाक्यानि रचयत। प्रतिदिनम् एकदा स्वीकृत्य तद् धातोः लट् लकार किं, लृट् लकार किम्, इत्वस्तु प्रयोगं किम्, इत्वा प्रयोगं किम् इति प्रयत्नं करोतु। पूर्णिमाजी भवती पठति वा? एक मञ्जुषा दत्तमस्ति, पठति वा? हरि ओम् मणिजी। पठतु। पठति इति धातु, पठति इति शब्दमस्ति। किं लकार? लट् लकार। लट् लकार। एक उदाहरणवाक्यं वदतु। बालिका पुस्तकं पठति। उत्तमं। नारायणन्जी? not able to hear you in this break. इदानीं श्रूयते वा? Hello, yes, मणिजी। श्रूयते वा? धन्यवादः पूर्णिमाजी। अग्रे गच्छामः। नारायणन् महोदय, भवान् प्रयत्नं करोति वा? मीनाक्षी भगिनी, मीनाक्षी द्वयमस्ति। कृपया लास्ट् नेम् योजयतु। मीनाक्षी बी अस्ति, मीनाक्षी रवि। मीनाक्षी बी, मीनाक्षी रवि। कृपया यदा नामं दत्तमस्ति अत्र लिखन्तु। मीनाक्षी वदतु। पठिष्यति। नमस्ते भगिनी। मीनाक्षी, मीनाक्षी बी। वदतु। वाक्यं किम्? श्रव अहं मन्त्रालयं श्रव अहं श्लोकं पठिष्यति पठिष्यामि अहं वदन्नल पठिष्यामि श्वः अहं पुस्तकं पठिष्यामि। उत्तमं। पठिष्यामि। धन्यवादः रामः, हलो हलो, रामः ह्यः चलच्चित्रं गतवान्। पठतु अस्ति। ओके। रामः ह्यः श्लोकं पठितवान्। किं कृतवान्? वदतु भगिनि, किं कृतवान्? श्लोकं पठितवान्। श्लोकं पठितवान्। उत्तमं। गीता भगिनी वदतु। पठितवती। पठितवती इति प्रयोगः। अहं संस्कृतं पठितवती। अहं संस्कृतं पठितवती। पठितवती। इक्त्वा प्रयोगं वदतु। लक्ष्मी भगिनी अस्ति वा? दीपा? लक्ष्मी भगिनी अन्म्यूट् कृतवती। वदतु भगिनी। Yes, ma'am. पठित्वा
किं प्रयोगः अस्ति पठित्वा इक्त्वा प्रयोगम् इक्त्वा प्रत्ययः अस्ति वदतु एक वाक्यं वदतु बालकः पाठं another sentence I have to say okay बालकः श्लोकं बालकः पाठं पठित्वा क्रीडति क्रीडति बालकः पाठं पठित्वा खादति बालकः पाठं पठित्वा निद्रां करोति पठनस्य अनन्तरं एकः करोति ब्रेकिंग बालकः लक्ष्मीपति करोतु दीपा वदतु प्रपठ्य प्रपठ्य छात्रः पाठं प्रपठ्य परीक्षां लिखति प्रपठ्य बहु उत्तमं प्रिया तुमुन् प्रत्ययः पठितुम् पठितुं लकारः तुमुन् प्रत्ययः पठितुम् अहं कथा पठितुम् इच्छामि उत्तमं बहु उत्तमम् अहं कथां पठितुम् इच्छामि जया भगिनी प्रत्ययः बालकः पाठान् भगिनी पुनः वदतु बालकः श्रूयते वा श्रूयते श्रूयते भगिनि वदतु पुनः वदतु बालकः पाठान् विद्यालयं गच्छति पुनः वदतु बालकः बालकः पाठान् कदा लिखति पाठान् नास्ति अत्र पठन् पठन् बालकः रीडिङ्ग् and writing a कथा न श्रूयते भगिनि भवानी भगिनी सम्यक् न शृणोति अहं वदामि वा भवानी भगिनी भवती बालकः पाठं दूरदर्शनं पश्यति स्त्रीलिङ्ग पाठन् नास्ति पठन् बालकः पठन् दूरदर्शनं पश्यति अहं वदामि भवती वदतु पठन्ति शत्रुप्रत्यय स्त्रीलिङ्गपदम् हरियमणि महिला पठन्ति दूरदर्शनं पश्यति हलो हलो उत्तमं भगिनि एकनिमिषम् अहं लैन् स्विच् करोमि सम्यक् न शृणोति एकनिमिषं भगिनि एकनिमिषं लैन् इदानीं श्रूयते वा आं भगिनि
आम् उत्तमम् उत्तमम् उत्तमस्ति अग्रे वयं द्वितीयपाठं गच्छामः वाणिज्ये वदतु ఇది కరెక్ట్ అనుకోండి బాలకः పాఠం పఠన్ మిత్రేణ సహ వదతి కరెక్ట్ రైట్ प्रयत्नं करोतु पुनः वदतु भगिनि बालकः पाठं पठन् मित्रेण सह वदति वदति बालकः मित्रेण सह वदति पाठं படிச்சுட்டே சொல்றான் उत्तमम् का करोति सूक्तिः संगीता भगिनी अस्ति वा आं भगिनी अहम् द्वितीयपाठस्य नमः सर्वेभ्यः इदानीं वयं द्वितीयपाठस्य सूक्ति पश्यामः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः सूक्ति इत्युक्ते सु प्लस् उक्ति सु यानि सुन्दरम् उक्ति कथनम् in English we would say it is a beautiful saying आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः पदविभागः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः शरीरस्थो इत्युक्ते शरीरे स्थितः इति पदविभागः प्रतिपदार्थम् आलस्यं पदम् आलस्यः नपुंसकलिङ्ग द्वितीयविभक्तिपदम् आलस्यम् एकवचनम् आलस्यः इत्युक्ते लेज़ी पर्सन् आलस्यम् इत्युक्ते लेज़िनेस् मनुष्याणां पदं मनुष्यः पुल्लिङ्गं षष्ठीविभक्ति बहुवचनरूपं मनुष्यस्य मनुष्ययोः मनुष्याणाम् इति मनुष्याणाम् इत्युक्ते आफ् ह्यूमन्स् आर् आफ् पीपल् इति अर्थः शरीरस्थो शरीरे स्थितः नपुंसकलिङ्गपदं प्रथमा विभक्ति एकवचनं शरीरे स्थितः मीन्स् सिचुएटेड इन द बॉडी और लोकेटेड इन द बॉडी शरीरे विद्यमान शरीरे तिष्ठति इति अर्थः इदानीं किं तिष्ठति आलस्यं मनुष्याणां शरीरे स्थितः आलस्य मनुष्याणां शरीरे अस्ति चेत् कथमस्ति महान् रिपुः अस्ति महान् इत्युक्ते ग्रेट् और् वेरि बिग् महत् शब्दं पुल्लिङ्गशब्दं प्रथमा विभक्ति एकवचनं महान् रिपुः रिपुः इत्युक्ते एनिमि शत्रु प्रथम विभक्ति पुल्लिङ्गम् एकवचनशब्दं रिपुः पश्यतु आलस्यं लेज़िनेस् हि मनुष्याणाम् आफ् पीपल् शरीरे स्थितः which is located in a person's body is a महान् रिपुः is the biggest enemy अन्वयं पश्यामः अन्वयम् इत्युक्ते किम् अन्वयम् इत्युक्ते just rearrangement of these words from poetry to prose with a logical meaning आलस्यं मनुष्याणां शरीरस्थः महान् रिपुः अस्ति इति अर्थः तात्पर्यं पश्यामः आङ्ग्लभाषया वदामि चेत् laziness that resides in a person's body is its biggest enemy. It is like a lock on our intelligence. It will prevent us from achieving bigger things. सर्वे अवगतं वा? किमपि समस्या अस्ति चेत् पृच्छतु कृपया.
बहु सम्यक् भगिनी, बहु सम्यक्। संशयं नास्ति भगिनी, If I'm allowed to say, actually this particular sukti has a second part. The first part which says the laziness is the worst enemy. There is another part which says hard work is the best friend. Nastu dhyamasammo bandhuः कृत्वा यं नावसीदति इति वाक्यम्। धन्यवादः। उत्तमं भगिनी, ग्रूप् मध्ये शेर् करोतु। अस्तु भगिनि, बहु सम्यक्। आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः। उत्तमम्। नूतन व्याकरणपाठं पश्यामः। विशेषण विशेष भावः। प्रथमपाठे किम्? अलमेलु भगिनी अन्म्यूट् कर्तुं शक्यते वा? आदि हरि ओं वाणी श्रूयते वा? चिन्ता मास्तु, चिन्ता मास्तु। उमामणि भवती पठति वा? उमामणि पठतु। विशेषण विशेष भावः प्रथमपाठे किं पठितवन्तः? पठतु। प्रथमपाठे चतुरः बालः विद्यालयं गच्छति, चतुरा बालिका गच्छति। चतुरा बालिका विद्यालयं गच्छति, चतुरं मित्रं विद्यालयं गच्छति, चतुराः बालकाः विद्यालयं गच्छन्ति, चतुराः बालिकाः विद्यालयं गच्छन्ति, चतुराणि मित्राणि विद्यालयं गच्छन्ति। उत्तमम्। उत्तरा भगिनी? अत्र चतुरः, चतुरा, चतुरं, चतुराः इति पदानि चतुरः विशेषणं, बालकः विशेष्यम्, एकवचनं पुल्लिङ्गम्। चतुरा विशेषणं, बालिका विशेष्यम्, एकवचनं स्त्रीलिङ्गम्। चतुरम् एकनिमिषं सर्वे चतुरः, चतुरा, चतुराः, चतुराणि। विभक्ति का विभक्ति अस्ति? प्रथमा विभक्ति वा द्वितीया विभक्ति वा? अन्य सर्वे म्यूट् करोतु भगिनी मा, अन्य सर्वे म्यूट् करोतु। उत्तरा भगिनी एव उत्तरं ददाति। वदतु उत्तरा भगिनी। चतुरः, चतुरा, चतुरम् इति पदं प्रथमविभक्ति प्रथमविभक्तिरूपेण एव भविष्यति। बालकः, बालिका, बालकाः इति पदानि प्रथमविभक्त्यः रूपेण भवति। तादृशं विशेषणपदमपि प्रथमविभक्तयः रूपेण एव भवति। धन्यवादः। अग्रे वयं विभक्तिरूपेण विशेषणपदं किं भवति इति पश्यामः। पूर्णिमाजी भवती पठतु। पूर्णिमाजी अस्ति वा? नो प्राब्लम्। पठति वा? चिन्ता मास्तु। लक्ष्मी भगिनी पठतु। सुन्दरः रामः अयोध्यानगरे वसति। अत्र विभक्ति का? सीता। एकनिमिषं। सुन्दरः रामः
विभक्ति का प्रथम विभक्ति प्रथमा विभक्ति रामः इति पदं प्रथमा विभक्ति सुन्दरः अपि प्रथमा विभक्ति रूपेण भवति द्वितीयवाक्यं पठतु सीता सुन्दरं रामं पश्यति विभक्ति का द्वितीय विभक्ति द्वितीया विभक्ति रामम् इति पदं द्वितीया विभक्ति अस्ति सुन्दरं रामम् धन्यवादः लक्ष्मी भगिनी दिया भवती प्रयत्नं करोतु तृतीयवाक्यं सीता सुन्दरेण रामेण सह वनं गच्छति शबरी एकनिमिषम् अत्र विभक्ति वदतु सीता प्रथम विभक्ति प्रथमा विभक्ति सुन्दरेण रामेण तृतीया विभक्ति उत्तमं तृतीया विभक्ति तादृशं रामेण इति पदं भवति चेत् सुन्दरेण सुन्दरः इति पदं सुन्दरेण इति भवति धन्यवादः दिया दीपा भवती पठतु चतुर्थवाक्यम् शबरी सुन्दराय रामाय फलं ददाति रामाय चतुर्थी विभक्ति सुन्दराय विशेषणपदं चतुर्थी विभक्ति चतुर्थी विभक्तेः भवति उत्तमं वैद्यशर्मा महोदय भवान् प्रथमवाक्यं पठतु सुन्दराते रामाते हनुमान् ऊर्मिकं स्वीकरोति पंचमी विभक्ति रामात् सुन्दरात् रामात् सुन्दरात् विशेषणः रामात् विशेष्यः हनुमान् ऊर्मिकं स्वीकरोति उत्तमम् शुभश्री भगिनी भवती वदतु षष्ठमवाक्यं सुन्दरस्य रामस्य पिता दशरथः सुन्दरस्य रामस्य षष्ठी विभक्ति उत्तमं सुन्दरस्य विशेषणं रामस्य विशेष्यपदम् पदद्वयं षष्ठी विभक्तेः भवति श्रीप्रियजी अन्तिमवाक्यं पठतु उत्तमं भगिनि श्रीप्रियाजी पठति वा सुन्दरे रामे लक्ष्मणः अपि सप्तमी विभक्ति सुन्दरे विशेषणं रामे विशेष्यं फ्रेंडशिप अपेक्षणे स्नेहं करोति प्रियः स्नेहः आधारः इति क्रियापदं भवति चेत् सप्तमी विभक्तेः प्रयोगं भवति धन्यवादः उत्तमं भगिनि सुन्दरः रामः प्रथमा विभक्ति सुन्दरं रामं शब्दः किं विभक्तेः भवति तद् विभक्तेः एव विशेषणपदमपि भवति अग्रे उदाहरणं सर्वे लिखामः इदानीमेव लिखामः चतुरः चतुरं चतुरेण चतुराय चतुरात् चतुरस्य चतुरे चतुरः इति पदस्य विशेषणप्रयोगं सप्तमी विभक्तेः भवति इदानीं सर्वे पुस्तकं स्वीकृत्य उदाहरणवाक्यानि लिखन्तु निमिषद्वयम् अहं ददामि எல்லாரும் வந்து sentence எழுதுங்க for each of the example given there and then we can unmute and read
कोऽपि सन्देहः अस्ति वा? न भगिनि। सर्वे लिखन्तु, अनन्तरं वदामः। सम्यक् भाषणं करोति। उत्तमं। चतुरः बालकः चतुरः बालकः सम्यक् भाषणं करोति। उत्तमम्। Actually, I thought of one more sentence, but I don't know whether it is correct. चतुरः बालकः सम्यक् उत्तरं ददाति इति, but ददाति வந்து fourth வந்துடுமே எனக்கு டவுட் ஆயிடுது, அதனால அதை மாத்திட்டேன். उत्तरं ददाति कस्मै ददाति? सम्यक् उत्तरं ददाति। कथं ददाति? सम्यक् ददाति। कस्मै ददाति? टु हूम्? आचार्यम्। आचार्याय। अत्र चतुर्थी विभक्ति भवति। उत्तरं ददाति कस्मै ददाति? आचार्याय, अध्यापकाय। अत्र चतुर्थी विभक्ति भवति। उत्तमं प्रियाजी। द्वितीया विभक्ति का वदति? मीनाक्षी भगिनी। मीनाक्षी भगिनी वदतु। अन्ये सर्वे म्यूट् कुर्वन्तु। मीनाक्षी भगिनी वदतु। चतुरं बालकः विद्यालयं गच्छति। चतुरं बालकः विद्यालयं गच्छति। अत्र बालकः इति पदं विभक्ति किम्? प्रथमा विभक्ति। प्रथमा विभक्ति चेत् विशेषणपदम् अपि प्रथमा विभक्तेः भवति। चतुरं बालकं विद्यालयं गच्छति। चतुरं बालकं विद्यालयं गच्छति अशुद्धवाक्यमस्ति। द्वितीया विभक्तेः रूपेण वाक्यानि भवितुमर्हन्ति। अम्बा चतुरं बालकम् आह्वयति। अध्यापकः चतुरं बालकं। That has to be the object. कर्मपदे पदरूपेण भवति। तदस्ति द्वितीया विभक्ति। चतुर means clever. Clever. अम्बा चतुरं बालकम् आह्वयति। Mother calls the clever boy. अध्यापकः चतुरं बालकम् आह्वयति। उत्तमं। द्वितीया विभक्ति एक अपि उदाहरणम् अन्य कोऽपि वदतु। रामः चतुरं बालकं मधुरं ददाति। चतुरं दद् धातु भवति चेत् विभक्ति का? चतुर्थी। चतुर्थी विभक्ति। चतुराय बालकाय मधुरं ददाति। बालकाय दद् धातु चेत् अस्ति चेत् चतुर्थी विभक्तेः रूपेण एव भवति। चिन्ता मास्तु, प्रयत्नं करोतु। द्वितीया विभक्ति अन्य कोऽपि वदतु। एकनिमिषं। प्रिया महेश्जी भवती वदतु। अन्य सर्वे म्यूट् कुर्वन्तु। चतुरं बालिका चतुरं गीतं गायति। बालिका चतुरं बालिका गीतं गायति। नास्ति भगिनि। चतुरम् इति पदम् अत्र लिङ्गं किम्?
नपुंसकलिङ्गम् नपुंसकलिङ्गं नास्ति चतुरम् इति पदं द्वितीया विभक्ति चतुरः चतुरं रामस्य समानमस्ति पुल्लिङ्गपदमेव भवति अन्य कोऽपि वदतु एकनिमिषं दीपा वदतु अन्य दीपा वदतु छात्राः चतुरं गुरुं पृच्छति चतुरं गुरुं पृच्छति उत्तमम् इंटेलिजेंट टीचर द स्टूडेंट्स आस्क उत्तमम् छात्राः चतुरं गुरुं पृच्छति उत्तमम् तृतीय विभक्ति चतुरेण का वदति प्रिया भगिनी वदतु बाला चतुरेण मित्रेण सह विदेशं गच्छति विदेशं गच्छति चतुरेण मित्रेण सह मित्रं शब्दम् इति नपुंसकलिङ्गपदमस्ति पुल्लिङ्गपदस्य समानमेव भवति तादृशं चतुरेण मित्रेण विदेशं गच्छति उत्तमं चतुराय सः नास्ति सः अस्ति चतुरेण मित्रेण सह विदेशं गच्छति चतुराय चतुर्थी विभक्ति का वदति पूर्णिमा जी पूर्णिमा जी वदतु पूर्णिमा जी वदतु अम्बा चतुराय पुत्राय अन्नं ददाति अम्बा चतुराय पुत्राय अन्नं ददाति उत्तमं चतुरात् रम्या भगिनी वदतु चतुरात् शिष्यात् उत्तरम् आगच्छति आन्सर् के कम्स् फ्रम् इंटेलिजेंट उत्तमम् उत्तरम् आगच्छति उत्तमं लूस् इंग्लिश ट्रान्स्लेशन् अस्ति चतुरात् शिष्यात् अहं पुस्तकं स्वीकरोमि पुस्तकं स्वीकरोमि उत्तमं संज्ञा चतुरस्य षष्ठी विभक्ति का वदति अहम् इत्युक्ते का भवानी भवानी जी वदतु चतुरस्य बालकस्य गृहं गच्छति सः चतुरस्य बालकस्य गृहं गच्छति he goes to a clever boy's house उत्तमं बहु उत्तमं चतुरे चतुरे कृष्णे पाण्डवाय सहायं करोति साहाय्यं करोति साहाय्यम् इति पदं षष्ठी विभक्ति भवति भगिनि सप्तमी विभक्ति नास्ति अन्य कोऽपि वदतु संख्या एकनिमिषं सुभश्री भगिनी चतुरे कृष्णे पाण्डवाः निष्यन्ति इति वक्तुं शक्यते अन्य सर्वे म्यूट् कुर्वन्तु निष्यन्ति पाण्डवा लैक् इंटेलिजेंट कृष्णा अन्य सर्वे म्यूट् करोतु चतुरे कृष्णे पाण्डवाः निष्यन्ति उत्तमम् अन्य एक उदाहरणं वदतु का वदति संध्या भगिनी वदतु चतुरे बालके मित्रः स्नीह्यति I took only that from me. निश्चिते उत्तममस्ति चतुरे बालके मित्रः नास्ति मित्रः इत्युक्ते सूर्यभगवान् अस्ति I thought லக்ஷ்மணः அது I just போட்டேன்னு நினைக்கிறேன் ராமேந்திர அந்த இதுல எக்ஸாம்பிள்ல வந்தது இல்ல लक्ष्मणः उत्तममस्ति मित्रः इत्युक्ते सूर्यः अर्थमस्ति मित्रम् इत्युक्ते
फ्रेंडशिप सखयः तादृशं विशेष भावभेदाः भिन्न भिन्न भवति कथं भवति गुणवाचकशब्दाः गुणं वर्णयति सः दयालुः सः दुष्टः भाषा सरला इति गुणं वर्णयति रङ्गः अपि वर्णयति कलर् श्वेतः कृष्णः श्वेतं पुष्पं कृष्णः मेघः रक्तः स्यूतः रेड् बैग् रक्तः स्यूतः पीतं वस्त्रम् इति रङ्गं वर्णयति आकारः कथमस्ति उन्नतः अस्ति वा विशालः अस्ति वा दीर्घः लाङ्ग् अस्ति वा लघु स्माल् अस्ति वा थिन् फाट् इति स्थूलः कृशः इति आकारः वर्णयति स्वादः अपि गुणवाचकशब्दः मधुरः आम्लः तिक्तः कालबोधकः प्राचीनतमा भाषा संस्कृतभाषा अस्ति अहं नवीनं स्यूतं क्रीणामि ऐ वाण्ट् नूतनं नवीनम् इति पुरातनानि मन्दिराणि ओल्ड् टेम्पल् स्पर्शबोधकः एक वस्तु अस्ति यदि वयं स्पर्शं करोति चेत् कथमस्ति कठोरः अस्ति कोमलः अस्ति पुष्पं कोमलम् अस्ति इति गुणवाचकशब्दाः भवति द्वितीयभेदः संख्यवाचकाः कति इति शब्दस्य उत्तरं भवति कति बालकाः एकबालकाः कति महिलाः एकमहिला द्वे महिले तिस्रः महिलाः इति भवति चेत् तदपि विशेषणभावमेव भवति गुणवाचकशब्दाः संख्यवाचक नम्बर् आङ्ग्लभाषायामपि समानमेव वयं वदामः टाल् ट्री इति अस्ति उन्नतः वृक्षः one tall tree one अपि ट्री वर्णयति यदा संख्या भवति तदपि वृक्षं वर्णयति one tall tree सर्वनामपदमपि विशेषणरूपेण भवति अम्बा तं बालकम् आह्वयति मदर् कॉल्ड that boy which boy that boy that इति पदं तं बालकम् आह्वयति कॉल्ड which इति पदस्य उत्तरं भवति तदपि विशेषणरूपेण एव भवति गुणवाचक विशेषणपदं गुणं वर्णयति रङ्गः वर्णयति स्वादः वर्णयति कालं वर्णयति अथवा संख्या कति वृक्षाः सन्ति कति बालकाः सन्ति कति महिलाः सन्ति इति प्रश्नान् उत्तरं ददाति चेत् तदपि विशेषणपदरूपेण भवति सर्वनामपदमपि तादृशं वर्णयति सः बालकः गच्छति किं बालकः सः बालकः कीदृशबालकः सः बालकः गच्छति तस्य छात्रस्य नाम उमेशः अस्ति कस्य छात्रस्य तस्य that boy's name is उमेशः इति भवति तस्य छात्रस्य नाम उमेशः रामः अस्ति इति विशेष भावभेदाः किं गुणवाचकः संख्यावाचकः सर्वनामपद तादृशं त्रयः भेदाः भवति अग्रे वयं संख्यावाचकरूपाणि पश्यामः संख्यावाचकम् इत्युक्ते किम् एकं द्वे त्रीणि चत्वारि पञ्च षट् इति संख्या भवति तदेव संख्यावाचकपदमस्ति अत्र एकं द्वे त्रीणि चत्वारि समानं लिङ्गभेदं भवति एकः बालकः एका बालिका एकं फलम् इति भवति
पञ्चसङ्ख्याः अनन्तरं भेदः नास्ति। पञ्चबालकाः, पञ्चबालिकाः, पञ्चफलानि इति भवति। 1 2 3 4 4 numbers have लिङ्गभेदम्। अत्र पुल्लिङ्गपदं स्त्रीलिङ्गपदं नपुंसकलिङ्गं भिन्न भिन्न भवति। पञ्चसङ्ख्याः अनन्तरं अत्र भेदः नास्ति। There is no difference after the fifth. 1 2 3 4 भेदः अस्ति। कथं भवति? किं शब्दस्य समानरूपेण भवति। किं शब्दः? श्रीप्रियाजी, किं शब्दस्य एकवचनरूपं पुल्लिङ्गपदं वदतु। कः, एकवचनमेव। कः संख्या एकमस्ति। कः, कं, केन, कस्मै, कस्मात्, कस्य, कस्मिन् तद् अस्ति एकवचनरूपेण भवति। किं शब्दं? समानम् एकम् इति पदस्य पुल्लिङ्गपदं भवति। एकः, एकम्, एकेन, एकस्मै, एकस्मात्, एकस्य, एकस्मिन् इति भवति। एकः बालकः, एकं बालकम्, एकेन बालकेन, एकस्मै बालकाय, एकस्मात् बालकात्, एकस्य बालकस्य, एकस्मिन् बालके नगरे इति भवति। स्त्रीलिङ्गपदम् अत्र किम् अस्ति? का पठति? भवानी भगिनी पठतु। एकवचनरूपेण का, कां, कया, कस्यै, कस्याः, कस्याः, कस्याम् इति भवति। तादृशम् एका, पठतु। स्त्रीलिङ्गपदं पठतु। एका, एकाम्, एकया, एकस्यै, एकस्याः, एकस्याः, एकस्याम्, एकस्याम्। ए इति उपसर्गं मिलति चेत् अत्र एक इति संख्या भवति। धन्यवादः, उत्तमं। धन्यवादः। जया भगिनी पठति वा? नपुंसकलिङ्गं कथं भवति? पठति जी। एकम्, एकम्, एकेन, एकस्मै, एकस्मात्, एकस्य, एकस्मिन्। एकस्मिन्, उत्तमं। वैद्य शर्मा महोदय, एका इति स्त्रीलिङ्ग संख्या अस्ति। एका बालिका। अनन्तरं वदतु। एकाम्, एकं बालिकाम्, एकया बालिकया, एकस्यै एकस्यै बालिकायै, उत्तमम्। एकस्याः बालिकायाः, उत्तमम्, अग्रे वदतु। सम्यक् वदतु। एकस्याः बालिकायाः, एकस्याः बालिकायाः षष्ठी अपि, षष्ठी एकस्याः बालिकाया, एकस्यां बालिकायाम्। उत्तमम्। एकस्यां बालिकायां। शान्तिजी, भवती प्रयत्नं करोतु। नपुंसकलिङ्गं पदं स्वीकरोतु। एकं फलम्। एकं फलम्, द्वितीय एकं फलम्, तृतीय एकेन फलेन, चतुर्थी एकस्मै फलस्मै, एकस्मै फलस्मै। फलस्मै नास्ति। अत्र शब्दः किम्? रामः रामं, रामः रामं, फलं फलं फलेन। रामशब्दस्य समानमस्ति तृतीया विभक्तेः अनन्तरं।
चतुर्थी चतुर्थी विभक्ति का சதுர்த்தி வந்து ராமேभ्यः so रामेभ्यः बहुवचनमस्ति भगिनी अत्र एकवचनमेव சதுர்த்தி வந்து தேவா அது ராமாய एकस्मै பலாயை पलाय பஞ்சமி வந்து ஏகஸ்மாத் பலாத் षष्ठी एकस्य फलस्य उत्तमम् सप्तमी एकस्मिन् फलस्मिन् एकस्मिन् फलस्मिन् फलस्मिन् नास्ति सप्तमी विभक्ति का देवे एकस्मिन् फले फले एकस्मिन् फले इति भवति फले उत्तमम् समानं संख्या द्वि म्यूट् करोतु शान्ति भगिनी द्वौ द्वे द्वे द्वौ द्वे द्वे द्वाभ्यां द्वाभ्यां बहु सुलभमस्ति का प्रयत्नं करोति पुल्लिङ्गपदं प्रथमा रम्या भगिनी प्रयत्नं करोतु द्वौ द्वितीया द्वौ तृतीया द्वाभ्यां शब्दं वदतु भगिनी द्वौ बालकौ द्वौ बालकौ द्वौ बालकं बालकां बालकः बालकं बालकः बालकं द्वितीया विभक्ति का रामम् एकवचनम् அப்படிதானே एकवचनं नास्ति भगिनी द्वितीया विभक्ति अस्ति द्विवचनमस्ति இல்லவாணி द्वितीया विभक्तिயில ராமः ராமம் தான வரும் ಅದನ್ನ ಏಕವಚನ ಓಹೋ ದ್ವಿವಚನ ಓಕೆ ಓಕೆ ಅಂಡರ್ಸ್ಟುಡ್ प्रथमा विभक्ति द्वौ बालकौ द्वितीया विभक्ति द्वौ बालकौ तृतीया विभक्ति द्वाभ्यां बालकाभ्यां चतुर्थी द्वाभ्यां बालकाभ्यां पंचमी द्वाभ्यां बालकाभ्यां षष्ठी द्वयोः बालकयोः उत्तमं बालकयोः सप्तमी द्वयोः बालकयोः उत्तमं द्वयोः बालकयोः प्रिया भगिनी स्त्रीलिङ्गपदं प्रयत्नं करोतु लता द्वे श्रूयते वदतु भगिनि द्वे द्वे लते द्वे लते द्वे लते तृतीया द्वे लताभ्यां द्वे लताभ्यां नास्ति तृतीया द्वाभ्यां लताभ्यां सारी उत्तमं द्वाभ्यां लताभ्यां चतुर्थी द्वाभ्यां लताभ्यां पंचमी द्वाभ्यां लताभ्यां षष्ठी द्वयोः करेक्ट मैम प्रोनाउंसिएशन द्वयोः लतयोः उत्तमं सप्तमी द्वयोः लतयोः उत्तमम् उत्तमम् उत्तरा भगिनी प्रयोगं करोतु पुष्पं द्वे
द्वे पुष्पे द्वे पुष्पे तृतीय विभक्ति द्वाभ्यां पुष्पाभ्यां 3, 4, 5 6 द्वाभ्यां पुष्पाभ्यां द्वयोः पुष्पयोः सप्तमी द्वयोः अगेन पुष्पयोः उत्तमम् द्वौ अत्र पश्यतु सर्वे समानमस्ति प्रथमा द्वितीया विभक्ति द्वौ रामौ लते लते फले फले इति समानमेव द्वे इति भवति त्रयः अत्र त्रयः तिस्रः त्रीणि इति भवति त्रयः तिस्रः त्रीणि अत्र पश्यतु पुल्लिङ्गपदं त्रयः पश्यामः त्रयः त्रिभ्यः त्रयाणां त्रिषु इति भवति कस्य शब्दस्य समानमस्ति बिः व्यः स्त्रीलिङ्गपदस्य समानमस्ति लता शब्द लताभ्यः इति भवति त्रयः अत्र दोषमस्ति भगिनि त्रयः त्रीन् इति भवति अहं शुद्धं करोमि त्रयः त्रीन् इति भवति त्रयः त्रिभिः एकनिमिषम् इदानीमेव करोमि त्रीन् इति भवति त्रयः त्रीन् त्रिभिः त्रिभ्यः त्रयाणां त्रिषु का प्रयत्नं करोति त्रयः हरिशब्दं కూడా ఇప్పుడేదన్నా हरिशब्दम् अपि समानमस्ति हरिशब्दं स्त्रीलिङ्गपदस्य समानमस्ति यदि वयं स्त्रीलिङ्गपदं मनसि स्थापयामः चेत् सर्वे समानमस्ति का प्रयत्नं करोति सा प्रयत्नं कृतवती सा प्रयत्नं करोतु इदुवरेकं पण्णादवा पण्णुको मीनाक्षी भगिनी भवती करोतु अग्रे उमा भगिनी करोतु त्रयः पुरुषः शब्दं भगिनी पुरुषः त्रयः पुरुषः पुरुषाः त्रीन् पुरुषान् त्रिभिः रामैः पुरुषैः उत्तमं बहु उत्तमं त्रिभिः पुरुषैः उत्तमं त्रिभ्यः पुरुषेभ्यः उत्तमं त्रिभ्यः पुरुषेभ्यः उत्तमं त्रयाणां पुरुषाणां त्रिषु पुरुषेषु बहु सम्यक् भगिनी बहु सम्यक् अग्रे बहु सम्यक् स्त्रीलिङ्गपदं का प्रयत्नं करोति उमा भगिनी प्रयत्नं करोतु तिस्रः महिलाः तिस्रुभिः महिलाभिः तिस्रुभ्यः महिलाभ्यः
तिसॄणां महिलानां तिसृषु महिलासु महिलासु भवति चेत् सु इति भवति तिसृषु महिलासु इति भवति उत्तमं भगिनि अग्रे नपुंसकलिङ्गं का प्रयत्नं करोति पत्रं उमामणि भगिनि एकनिमिषं वा उमामणि भगिनि भवती प्रयत्नं करोतु त्रीणि पत्राणि त्रीणि पत्राणि त्रिभिः पत्रैभिः नास्ति तस्य शब्दस्य समानं पत्राणि पत्रैः त्रिभिः पत्रैः उत्तमं पत्रेभ्यः उत्तमं पत्रेभ्यः त्रयाणां पत्राणां त्रिषु पत्रेषु उत्तमं बहु उत्तमं समानं चत्वारः का प्रयत्नं करोति चत्वारः अहं चित्ता भवती प्रयत्नं न कृतवती का न कृतवती सा प्रयत्नं करोतु सन्ध्या प्रयत्नं करोतु सन्ध्या रघु चत्वारः what is the word ma'am चत्वारः देवाः चत्वारः देवाः चत्वारः देवानि देवानि नास्ति देवाः चत्वारः देवाः चत्वारः देवाः द्वितीया विभक्ति का देवानि देवान् अस्तु चतुरः देवान् चतुरः देवान् चतुर्भिः देवभिः देवभिः नास्ति पुल्लिङ्गपदमत्र किम् रामशब्दं पश्यतु चतुर्भिः देवैः चतुर्भिः देवैः चतुर्भ्यः देवेभ्यः चतुर्भ्यः देवेभ्यः चतुर्णां दोषमस्ति चतुर्णाम् इति भवति चतुर्णां शुद्धं करोमि चतुर्णां देवानां चतुर्षु देवेषु चतुर्षु देवेषु उत्तमं स्त्रीलिङ्गपदम् शान्ति भगिनी प्रयत्नं करोतु चतस्रः नदी शब्दं प्रयत्नं करोति वा प्रयत्नं करोति करोतु चतस्रः नद्यः चतस्रः नदीः दीर्घमस्ति चतुर्भिः चतस्रभिः चतस्रुभिः नदीभिः चतस्रुभ्यः नदीभ्यः पञ्चमी समानं
समानम् अस्ति चतुर्भ्यः नदीभ्यः चतस्रुभ्यः नदी अत्रापि दोषमस्ति भगिनि अहम् इण्टर्नेट् मध्ये कृतवती अत्र दोषमस्ति चतस्ॄणाम् इति भवति अहं टेक्स्ट् करोमि चतस्ॄणाम् नदीषूणां नास्ति नदीनाम् सप्तमी चतस्रुषु नद्यषु नदी शब्दं पश्यतु बहुवचनं चतस्रुषु बहुवचनं षष्ठी विभक्ति का किं नदीषु इति भवति चतस्रुषु नदीषु इति भवति एकनिमिषं वदतु शान्ति भगिनी धन्यवादः उत्तमं भगिनि का प्रश्नं पृच्छति वदतु भगिनि சத்துர சப்தத்துல வித்தியா வந்து எனக்கு அது கரெக்டா மேம் சத்துரः चतुरः इति भवति पुस्तके एव उदाहरणं दत्तमस्ति சத்துரம் வராதாங்க चतुरं नास्ति अत्र चतुरः चत्वारः चतुरः तद् एक्सेप्शन् अस्ति चतुरः इति भवति ओके मैम ओके अत्र चतुरः चतुरः बालकाः क्षम्यतां चतुरः बालकान् इति भवति द्वितीया विभक्ति अस्ति चत्वारः बालकाः सन्ति चत्वारः बालकाः अध्यापकः आह्वयति अध्यापकः चतुरः बालकान् आह्वयति अत्र वयम् अवगच्छामः अत्र 4 बालकाः सन्ति इति यदि चतुरः इति क्लेवर् पदमस्ति अत्र अध्यापकः चतुरान् बालकान् आह्वयति इति भवति how to remember मैम सर्वे समानमस्ति भगिनि अत्र पश्यतु சத்துரம் வந்துருது மேம் வித்தியானோட சத்துரம் வந்துருது எனக்கு எப்படி ஞாபகம் வச்சுக்கணும் ஏதாவது டிப்ஸ் இருக்கா तद् एक्सेप्शन् अस्ति तदेव एक्सेप्शन् अस्ति अन्य सर्वं समानमस्ति चतुरः इति पदम् एव एक्सेप्शन् अस्ति अग्रे पञ्चसङ्ख्याः अनन्तरं सर्वे समानं पञ्च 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 पञ्चभिः इति भवति षड् षड् सप्त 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 सप्तभिः सप्तभ्यः सप्तभ्यः सप्तानां सप्तसु इति भवति अग्रे बहु सुलभमस्ति प्रतिदिनं प्रयत्नं करोतु एक संख्यां स्वीकरोतु संख्यां स्त्रीलिङ्गेषु प्रीवियस स्लाइड्ல நபும்சகலிங்கம் கரெக்ட்டா மேம் प्रीवियस ஸ்லைட்ல பஞ்சத்துல चत्वारः पञ्च नपुंसकलिङ्गं படிக்கல நம்ம न पठामि एकनिमिषं का प्रयत्नं करोति चत्वारि लक्ष्मी पञ्चमा यानम् इति स्वीकरोतु चत्वारि यानानि चतुर्भिः यानैः उत्तमम् स्लैड् मारितु भगिनि न भगिनि चत्वारि एव दृश्यते No ma'am, I am seeing त्रीणि त्रय इल्ले अम्मा now I can see sorry okay वदतु
ओके चतुर्भिः यानैः चतुर्भ्यः यानेभ्यः उत्तमम् चतुर्भ्यः यानेभ्यः चतुर्णां यानानां यानानाम् उत्तमम् चतुर्षु यानेषु यानेषु उत्तमं लक्ष्मी भगिनी थैंक यू अर्थं किं मैम अर्थम् इत्युक्ते किम् यानं यानम् इस् वेहिकल् लोकयानम् इत्युक्ते कार्यानम् ओके ओके जीप् यानम् इत्युक्ते जीप् यानम् इत्युक्ते वेहिकल् महोदय एकनिमिषम् पृच्छतु भवानी भगिनी पृच्छतु चतुर्षु यानेषु अथवा यानेषु शु एव भवति शु यदि शब्दस्य अनन्तरम् अन्तिम अक्षरम् अ अथवा आ इति भवति अत्र सु इति प्रयोगं भवति धन्यवादः अहं गूगल् ड्रैव् मध्ये स्थापयामः अत्र स्वीकरोतु गूगल् ड्रैव् पोट्रे दोषमस्ति स्लैड् फिक्स् पण्डित पोड्रे प्रथमपाठं समाप्तं प्रथमपाठस्य स्लैड् अहं स्थापयामः द्वितीयपाठमपि स्थापयामः अग्रे कः प्रश्नः पृच्छतु बहु सुलभमस्ति अत्र पश्यतु एक इति संख्या किं शब्दस्य समानं भवति पुल्लिङ्गपदं स्त्रीलिङ्गपदं नपुंसकलिङ्गपदम् अत्र चतुर्थी विभक्ति एव एक्सेप्शन् अस्ति एकस्मै बालकस्मै नास्ति एकस्मै बालकाय एकस्मै एकस्यै लतायै एकस्मै फलाय इति अत्र चतुर्थी विभक्ति एव एक्सेप्शन् अस्ति अङ्गदा मध्ये we will mostly make mistakes तत् मार्क् करोतु एकस्मै बालकाय एकस्यै लतायै एकस्मै फलायै इति द्वि इति संख्या बहु सुलभमस्ति द्वौ द्वौ द्वे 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 अन्य सर्वे द्वाभ्याम् इति भवति द्वयोः इति भवति षष्ठी सप्तमी विभक्तेः त्रयः इति पदं पश्यतु अत्र त्रयः त्रीन् अत्र दोषमस्ति अहं फिक्स् करोमि त्रयः त्रीन् त्रिभिः व्यः त्रयाणां त्रिषु इति भवति सर्वे लता शब्दस्य समानम् इति भवति त्रिभिः लताभिः क्षम्यतां त्रिभिः बालकैः इति भवति बालकैः अत्र त्रिभिः बालकभिः नास्ति त्रिभिः बालकैः तिसृभिः महिलाभिः त्रिभिः पुष्पैः पूजयामि चतुर्थी अपि समानमस्ति चतुर्भिः बालकैः चतस्रभिः महिलाभिः चतुर्भिः फलैः इति भवति चतुरः अत्र एक्सेप्शन् अस्ति चतुरः बालकाः बालकान् आह्वयन्ति चतुरः बालकाः पञ्च इति संख्यायाः अनन्तरं समानं भवति अत्र लिङ्गभेदं नास्ति पञ्च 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 पञ्चभिः यदि अत्र पुल्लिङ्गपदमस्ति पञ्चभिः बालकैः पञ्चभ्यः बालकेभ्यः पञ्चभ्यः बालकेभ्यः अत्र पञ्चभ्यः बालकभ्यः इति न लिखन्तु पञ्चभ्यः बालकेभ्यः पञ्चानां षष्ठी विभक्तेः दीर्घं भवति पञ्चानां षष्ठी विभक्ति एव दीर्घं भवति
பஞ்சானாம். எப்பவுமே ஷஷ்டி விபக்தியில தான் தீர்க்கம் வரும். பகுவச்சனம் பித்ருணாம் மாத்ருணாம் ஹரிணாம் குருணாம் இது दीर्घं भवति. पञ्चानां पञ्चसु आ इति अन्तिम अक्षरम् अस्ति. इच् प्लस् आ तदेव अत्र सु इति भवति. पञ्चसु पञ्चसु इति भवति. सप्तसु अष्टसु इति भवति. समापयामः. गृहपाठं सर्वे प्रयत्नं कुर्वन्तु. गृहपाठं वाक्यानि पुस्तके दत्तानि वाक्यानि स्वीकुर्वन्तु. वाक्यानि अनुवदतु. ट्रान्स्लेट् द सेण्टेन्सेस्. अत्र विभक्ति का इति लिखन्तु. अहं PDF प्रेषितवती. PDF मध्ये वाक्यानि अनेकानि वाक्यानि द्वितीयपाठे भवन्ति. तादृशं वाक्यं स्वीकुर्वन्तु. यथा वयं प्रथमपाठे कृतवन्तः तादृशं कुर्वन्तु. वाक्यानि स्वीकुर्वन्तु. अत्र विभक्ति का इति लिखन्तु. यदि समयः अस्ति चेत् संख्यायाः प्रयोगं कृत्वा अपि वाक्यानि रचयन्तु. एकः बालकः विद्यालयं गच्छति. अम्बा एकं बालकं पश्यति. अम्बा एकेन पुत्रेण सह मन्दिरं गच्छति. अम्बा एकस्मै पुत्राय अन्नं ददाति. एकस्मात् पुत्रात् अम्बा जलं स्वीकरोति. एकस्य पुत्रस्य नाम रामः अस्ति. एकस्मिन् गृहे एकस्मिन् रामे बालके अम्बा स्निह्यति इति वाक्यं रचयन्तु. अधिकाधिकं वयं वाक्यानि लिखामि चेत् अभ्यासः करोति चेत् बहु सुलभं भवति. It becomes very easy. Take each of the numbers and try writing. You don't have to write everything at the same on the same day. Adya पुल्लिङ्गपदम् एक इति एकः इति संख्यां स्वीकरोतु. पुल्लिङ्गपदं लिखन्तु. श्वः स्त्रीलिङ्गपदं लिखन्तु. प्रतिदिनं एक अट्लीस्ट for 1 2 3 4 ஏனா இதுல வந்து வேதம் அஸ்தி. அதனால அந்த 1 2 3 4 இந்த ஸ்திரீலிங்கத்துல வந்து you try writing. எழுத you will practice. Thursday गुरुवासरे वयं पुस्तके दत्तानि वाक्यानि पश्यामः. सर्वे अभ्यासं कृत्वा आगच्छन्तु. वर्गे वर्णयन्तु. You explain what is the vibhakti there in each of the set. कोऽपि प्रश्नः अस्ति वा? I have. वदतु भगिनि. त्रीन् अपि एक एक्सेप्शन् वा? त्रीन् द्वितीया अपि एक्सेप्शन् अस्ति. त्रयः त्रीन् रामशब्दस्य समानमस्ति. रामान् इति भवति. त्रीन् इति भवति. Tell me the page numbers for the Gruhapadam in chapter 2, ma'am. I think that a bunch of 4-5 pages la sentences கொடுத்திருக்காங்க. Okay. எல்லாமே கொடுத்திருக்கு. விபக்தி ரூபாணி தத்தமஸ்தி, சங்ख्या ரூபம் அப்படி தத்தமஸ்தி. ரெண்டுமே கொடுத்திருக்கு. சோ அதை எடுத்துட்டு என்ன விபக்தி, அங்க என்ன பிரயோகம் வந்திருக்கு, அங்க நாமபதம் கிம்மஸ்தி விசேஷண பத கிம்மஸ்தி, ராமபதம் விபக்தி கா விசேஷண பதம் விபக்தி கா சமானம் அஸ்தி. நாமபதம் விசேஷண பதம் சமானமேவ பவதி. அத வந்து நீங்க try to understand, translate the sentence. Translate பண்ணீங்கன்னா உங்களுக்கு understanding. So நூதன शब्दः अपि ज्ञातुं शक्यते. You will learn new words. धन्यवादः. कोऽपि प्रश्नः अस्ति वा? समयः अद्य अधिकं भवति. समापयामः. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति